श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। इच्छया क्रियतामद्य। इच्छया क्रियतामद्य। प्रतिकर्म तवोत्तमम्। प्रतिकर्म तवोत्तमम्। इच्छया क्रियतामद्य। इच्छया क्रियतामद्य। प्रतिकर्म तवोत्तमम्। प्रतिकर्म तवोत्तमम्। सप्रभाण्यवसज्यन्ताम्। सप्रभाण्यवसज्जन्ताम्। तवाङ्गे भूषणानि च। तवाङ्गे भूषणानि च। सप्रभाण्यवसज्यन्ताम्। सप्रभाण्यवसज्जन्ताम्। तवाङ्गे भूषणानि च। तवाङ्गे भूषणानि च। इच्छया क्रियतामद्य प्रतिकर्म तवोत्तमम्। सप्रभाण्यवसज्जन्ताम् तवाङ्गे भूषणानि च। साधु पश्यामि ते रूपम्। साधु पश्यामि ते रूपम्। संयुक्तं प्रतिकर्मणा। संयुक्तं प्रतिकर्मणा। साधु पश्यामि ते रूपम्। साधु पश्यामि ते रूपम्। संयुक्तं प्रतिकर्मणा। संयुक्तं प्रतिकर्मणा। प्रतिकर्माभिसंयुक्ता। प्रतिकर्माभिसंयुक्ता। दाक्षिण्येन वरानने। दाक्षिण्येन वरानने। प्रतिकर्माभिसंयुक्ता। प्रतिकर्माभिसंयुक्ता। दाक्षिण्येन वरानने। दाक्षिण्येन वरानने। साधु पश्यामि ते रूपम् संयुक्तं प्रतिकर्मणा। प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने। भुङ्क्ष्व भोगान् यथा कामम्। भुङ्क्ष्व भोगान् यथा कामम्। पिब भीरुरमस्व च। पिब भीरुरमस्व च। भुङ्क्ष्व भोगान् यथा कामम्। भुङ्क्ष्व भोगान् यथा कामम्। पिब भीरुरमस्व च। पिब भीरुरमस्व च। यथेष्टं च प्रयच्छत्वम्। यथेष्टं च प्रयच्छत्वम्। पृथिवीं वा धनानि च। पृथिवीं वा धनानि च। यथेष्टं च प्रयच्छत्वम्। यथेष्टं च प्रयच्छत्वम्। पृथिवीं वा धनानि च। पृथिवीं वा धनानि च। भुङ्क्ष्व भोगान् यथा कामम् पिब भीरुरमस्व च। यथेष्टं च प्रयच्छत्वम् पृथिवीं वा धनानि च। रमस्व मयि विस्रब्धा। रमस्व मयि विस्रब्धा। दृष्टमाज्ञापयस्व च। दृष्टमाज्ञापयस्व च। रमस्व मयि विस्रब्धा। रमस्व मयि विस्रब्धा। दृष्टमाज्ञापयस्व च। दृष्टमाज्ञापयस्व च। मत्प्रसादाललन्त्याश्च। मत्प्रसादाललन्त्याश्च। ललन्तां बान्धवास्तव। ललन्तां बान्धवास्तव। मत्प्रसादाललन्त्याश्च। मत्प्रसादाललन्त्याश्च। ललन्तां बान्धवास्तव। ललन्तां बान्धवास्तव। रमस्व मयि विस्रब्धा दृष्टमाज्ञापयस्व च। मत्प्रसादाललन्त्याश्च ललन्तां बान्धवास्तव। ऋद्धिं ममानुपश्यत्वम्। वृद्धिं ममानुपश्यत्वम्। श्रियं भद्रे यशश्च मे। श्रियं भद्रे यशश्च मे। ऋद्धिं ममानुपश्यत्वम्। वृद्धिं ममानुपश्यत्वम्। श्रियं भद्रे यशश्च मे। श्रियं भद्रे यशश्च मे। किं करिष्यसि रामेण। किं करिष्यसि रामेण। सुभगे चीरवाससा। सुभगे चीरवाससा। किं करिष्यसि रामेण। किं करिष्यसि रामेण। सुभगे चीरवाससा। सुभगे चीरवाससा। वृद्धिं ममानुपश्यत्वम् श्रियं भद्रे यशश्च मे। किं करिष्यसि रामेण सुभगे चीरवाससा। निक्षिप्तविजयो रामो। निक्षिप्तविजयो रामो। गतश्रीर्वनगोचरः। गतश्रीर्वनगोचरः। निक्षिप्तविजयो रामो। निक्षिप्तविजयो रामो। गतश्रीर्वनगोचरः। गतश्रीर्वनगोचरः। व्रतीस्थण्डिलशायी च। व्रतीस्थण्डिलशायी च। शङ्के जीवति वा न वा। शङ्के जीवति वा न वा। व्रतीस्थण्डिलशायी च। व्रतीस्थण्डिलशायी च। शङ्के जीवति वा न वा। शङ्के जीवति वा न वा। निक्षिप्तविजयो रामो गतश्रीवनगोचरः। व्रतीस्थण्डिलशायी च शङ्के जीवति वा न वा। न हि वैदेहि रामस्त्वां। न हि वैदेहि रामस्त्वां। द्रष्टुं वाप्युपलप्स्यते। द्रष्टुं वाप्युपलप्स्यते। न हि वैदेहि रामस्त्वां। न हि वैदेहि रामस्त्वां। द्रष्टुं वाप्युपलप्स्यते। द्रष्टुं वाप्युपलप्स्यते। पुरोबलाकैरसितैः। पुरोबलाकैरसितैः। मेघैर्ज्योत्स्नामिवावृताम्। मेघैर्ज्योत्स्नामिवावृताम्। पुरोबलाकैरसितैः। पुरोबलाकैरसितैः। मेघैर्ज्योत्स्नामिवावृताम्। मेघैर्ज्योत्स्नामिवावृताम्। न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते। पुरोबलाकैरसितैः मेघैर्ज्योत्स्नामिवावृताम्। न चापि मम हस्तात् त्वां। न चापि मम हस्तात् त्वां। प्राप्तुमर्हति राघवः। प्राप्तुमर्हति राघवः। न चापि मम हस्तात् त्वां। न चापि मम हस्तात् त्वां। प्राप्तुमर्हति राघवः। प्राप्तुमर्हति राघवः। हिरण्यकशिपुः कीर्तिम्। हिरण्यकशिपुः कीर्तिम्। इन्द्रहस्तगतामिव। इन्द्रहस्तगतामिव। हिरण्यकशिपुः कीर्तिम्। हिरण्यकशिपुः कीर्तिम्। इन्द्रहस्तगतामिव। इन्द्रहस्तगतामिव। न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः। हिरण्यकशिपुः कीर्तिम् इन्द्रहस्तगतामिव। चारुस्मिते चारुदती। चारुस्मिते चारुदती। चारुनेत्रे विलासिनी। चारुनेत्रे विलासिनी। चारुस्मिते चारुदती। चारुस्मिते चारुदती। चारुनेत्रे विलासिनी। चारुनेत्रे विलासिनी। मनोहरसि मे भीरु। मनोहरसि मे भीरु। सुपर्णः पन्नगं यथा। सुपर्णः पन्नगं यथा। मनोहरसि मे भीरु। मनोहरसि मे भीरु। सुपर्णः पन्नगं यथा। सुपर्णः पन्नगं यथा। चारुस्मिते चारुदती। चारुनेत्रे विलासिनी। मनोहरसि मे भीरु। सुपर्णः पन्नगं यथा। क्लिष्टकौशेयवसनां। क्लिष्टकौशेयवसनां। तन्वीमप्यनलङ्कृतां। तन्वीमप्यनलङ्कृतां। क्लिष्टकौशेयवसनां। क्लिष्टकौशेयवसनां। तन्वीमप्यनलङ्कृतां। तन्वीमप्यनलङ्कृतां। त्वां दृष्ट्वा स्वेषु दारेषु। त्वां दृष्ट्वा स्वेषु दारेषु। रतिं नोपलभाम्यहम्। रतिं नोपलभाम्यहम्। त्वां दृष्ट्वा स्वेषु दारेषु। त्वां दृष्ट्वा स्वेषु दारेषु। रतिं नोपलभाम्यहम्। रतिं नोपलभाम्यहम्। क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां। त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम्। अन्तःपुरनिवासिन्यः। अन्तःपुरनिवासिन्यः। स्त्रियः सर्वगुणान्विताः। स्त्रियः सर्वगुणान्विताः। अन्तःपुरनिवासिन्यः। अन्तःपुरनिवासिन्यः। स्त्रियः सर्वगुणान्विताः। स्त्रियः सर्वगुणान्विताः। यावत्यो मम सर्वासां। यावत्यो मम सर्वासां। ऐश्वर्यं कुरु जानकी। ऐश्वर्यं कुरु जानकी। यावत्यो मम सर्वासां। यावत्यो मम सर्वासां। ऐश्वर्यं कुरु जानकी। ऐश्वर्यं कुरु जानकी। अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः। यावत्यो मम सर्वासां। ऐश्वर्यं कुरु जानकी। मम ह्यसितकेशान्ते मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः त्रैलोक्यप्रवरा स्त्रियः मम ह्यसितकेशान्ते मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः त्रैलोक्यप्रवरा स्त्रियः तास्त्वां परिचरिष्यन्ति तास्त्वां परिचरिष्यन्ति श्रियम् अप्सरसो यथा श्रियम् अप्सरसो यथा तास्त्वां परिचरिष्यन्ति तास्त्वां परिचरिष्यन्ति श्रियम् अप्सरसो यथा श्रियम् अप्सरसो यथा। मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः तास्त्वां परिचरिष्यन्ति श्रियम् अप्सरसो यथा। यानि वैश्रवणे शुभ्रू यानि वैश्रवणे शुभ्रू रत्नानि च धनानि च रत्नानि च धनानि च यानि वैश्रवणे शुभ्रू यानि वैश्रवणे शुभ्रू रत्नानि च धनानि च रत्नानि च धनानि च तानि लोकांश शुश्रोणि तानि लोकां च शुश्रोणि मां च भुङ्क्ष्व यथा सुखम् मां च भुङ्क्ष्व यथा सुखम् तानि लोकांश शुश्रोणि तानि लोकां च शुश्रोणि मां च भुङ्क्ष्व यथा सुखम् मां च भुङ्क्ष्व यथा सुखम्। यानि वैश्रवणे शुभ्रू रत्नानि च धनानि च तानि लोकां च शुश्रोणि मां च भुङ्क्ष्व यथा सुखम्। न रामस्तपसा देवी न रामस्तपसा देवी न बलेन न विक्रमैः न बलेन न विक्रमैः न रामस्तपसा देवी न रामस्तपसा देवी न बलेन न विक्रमैः न बलेन न विक्रमैः न धनेन मया तुल्यः न धनेन मया तुल्यः तेजसा यशसापि वा तेजसा यशसापि वा न धनेन मया तुल्यः न धनेन मया तुल्यः तेजसा यशसापि वा तेजसा यशसापि वा। न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यः तेजसा यशसापि वा। पिब विहर रमस्व भुङ्क्ष्व भोगान् पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च धननिचयं प्रदिशामि मेदिनीं च पिब विहर रमस्व भुङ्क्ष्व भोगान् पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च धननिचयं प्रदिशामि मेदिनीं च मयि ललललने यथा सुखं त्वं मयि ललललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते त्वयि च समेत्य ललन्तु बान्धवास्ते मयि ललललने यथा सुखं त्वं मयि ललललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते त्वयि च समेत्य ललन्तु बान्धवास्ते। पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि ललललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते। कुसुमिततरुजालसन्ततानि कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि भ्रमरयुतानि समुद्रतीरजानि कुसुमिततरुजालसन्ततानि कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि विहर मया सह भीरुकाननानि कनकविमलहारभूषिताङ्गी कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि विहर मया सह भीरुकाननानि कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी। विहर मया सह वीरुकाननानि। इत्यार्षे इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये वाल्मीकीये आदिकाव्ये आदिकाव्ये चतुर्विंशतिसहस्रिकायां चतुर्विंशतिसहस्रिकायां संहितायां संहितायां सुन्दरकाण्डे सुन्दरकाण्डे प्रणयप्रार्थना नाम प्रणयप्रार्थना नाम विंशः सर्गः। विंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।